ओम नमो नारायणाय भगवते वासुदेवाय। श्री वेंकटेश्वर अष्टोत्तर शतनाम स्तोत्रम्। श्री वेंकटेशः श्रीनिवासो लक्ष्मीपतिरनामयः, अमृतांशो जगद्वन्द्यो गोविन्दशाश्वतः प्रभुः। शेषाद्रिनिलयो देवः केशवो मधुसूदनः, अमृतो माधवः कृष्णः श्रीहरिज्ञानपञ्जरः। श्रीवत्सवक्षाः सर्वेशो गोपालः पुरुषोत्तमः, गोपीश्वरः परं ज्योतिर्वैकुण्ठपतिरव्ययः। सुधातनुर्यादवेन्द्रो नित्ययौवनरूपवान्, चतुर्वेदात्मको विष्णुरच्युतः पद्मिनीप्रियः। धरापतिः सुरपतिः निर्मलो देवपूजितः, चतुर्भुजश्चक्रधरस्त्रिधामा त्रिगुणाश्रयः। निर्विकल्पो निष्कलङ्को निरन्तरो निरञ्जनः, निराभासो नित्यतृप्तो निर्गुणो निरुपद्रवः। गदाधरशार्ङ्गपाणिर्नन्दकीशङ्खधारकः, अनेकमूर्तिरव्यक्तः कटिहस्तो वरप्रदः। अनेकात्मा दीनबन्धुरार्तलोकाभयप्रदः, आकाशराजवरदो योगिहृत्पद्ममन्दिरः। दामोदरो जगत्पालः पापघ्नो भक्तवत्सलः, त्रिविक्रमः शिंशुमारो जटामकुटशोभितः। शङ्खमध्योल्लसन्मञ्जुकिङ्किणाढ्यकरण्डकः, नीलमेघश्यामतनुर्बिल्वपत्रार्चनप्रियः। जगद्व्यापी जगत्कर्ता जगत्साक्षी जगत्पतिः, चिन्तितार्थप्रदो जिष्णुर्दाशार्हो दशरूपवान्। देवकीनन्दनः शौरिः हयग्रीवो जनार्दनः, कन्याश्रवणतारेज्यः पीताम्बरधरो अनघः। वनमाली पद्मनाभो मृगयासक्तमानसः, अश्वारूढः खड्गधारी धनार्जनसमुत्सुकः। घनसारलसन्मध्यकस्तूरीतिलकोज्ज्वलः, सच्चिदानन्दरूपश्च जगन्मङ्गलदायकः। यज्ञरूपो यज्ञभोक्ता चिन्मयः परमेश्वरः, परमार्थप्रदशान्तः श्रीमान् दोर्दण्डविक्रमः। परात्परः परब्रह्मा श्रीविभुर्जगदीश्वरः। एवं श्रीवेङ्कटेशस्य नाम्नाम् अष्टोत्तरं शतं, पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभं। त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामान् अवाप्नुयात्। इति श्री ब्रह्माण्डपुराणे श्री वेङ्कटेश्वराष्टोत्तरशतनामस्तोत्रम्। ओम नमो नारायणाय भगवते वासुदेवाय।